अथ अष्टषष्ठितमः सर्गः। कथां कथयतां तेषां जयं चाकांक्षतां शुभम्। व्यतीता रजनी शीघ्रं शत्रुघ्नस्यामहात्मनः। ततः प्रभाते विमले तस्मिन् काले स राक्षसः। निर्गतस्तु पुराद् वीरो भक्ष्याहार प्रचोदितः। एतस्मिन्नन्तरे वीरः शत्रुघ्नो यमुनां नदीं तीर्त्वा मधुपुरद्वारि धनुष्पाणिरतिष्ठत। ततोर्धदिवसे प्राप्ते क्रूरकर्मा स राक्षसः। आगच्छत् बहुसाहस्रम् प्राणिनां भारमुद्वहन्। ततो ददर्श शत्रुघ्नं स्थितं द्वारि धृतायुधं। तमुवाच ततो रक्षः किमनेन करिष्यसि। ईदृशानां सहस्राणि सायुधानां नराधम भक्षितानि मया रोषात् कालेनानुगतो ह्यसि। आहारश्चाप्यसम्पूर्णो ममायं पुरुषाधम। स्वयं प्रविष्टोऽद्य मुखं कथमासाद्य दुर्मदे। तस्यैवं भाषमाणस्य हसतश्च मुहुर्मुहुः। शत्रुघ्नो वीर्यसम्पन्नो रोषादश्रोण्यवासृजत्। तस्य रोषाभिभूतस्य शत्रुघ्नस्य महात्मनः। तेजोमयामरीच्यस्तु सर्वगात्रैर्विनिष्पतन्। उवाच च सुसङ्क्रुद्धः शत्रुघ्नः स निशाचरम्। योद्धुमिच्छामि दुर्बुद्धे द्वन्द्वयुद्धं त्वया सह। पुत्रो दशरथस्याहं भ्राता रामस्य धीमतः। शत्रुघ्नो नाम शत्रुघ्नो बधाकाङ्क्षी तवागतः। तस्य मे युद्धकामस्य द्वन्द्वयुद्धं प्रदीयताम्। शत्रुस्त्वं सर्वभूतानां न मे जीवन् गमिष्यसि। तस्मिंस्तथा ब्रुवाणे तु राक्षसः प्रहसन्निव प्रत्युवाच नरश्रेष्ठं दिष्ट्या प्राप्तोऽसि दुर्मते। मम मातृश्वशुर्भ्राता रावणो नाम राक्षसः। हतो रामेण दुर्बुद्धे स्त्रीहेतोः पुरुषाधम। तच्च सर्वं मया क्षान्तं रावणस्य कुलक्षयम्। अवज्ञां पुरतः कृत्वा मया यूयं विशेषतः। निहताश्च हि ते सर्वे परिभूतास्तृणं यथा। भूताश्चैव भविष्याश्च यूयं च पुरुषाधमाः। तस्य ते युद्धकामस्य युद्धं दास्यामि दुर्मदे। तिष्ठत्वं च मुहूर्तं तु यावदायुधमानये। ईप्सितं यादृशं तुभ्यं सज्जये यावदायुधम्। तमुवाचाशु शत्रुघ्नः क्व मे जीवन् गमिष्यसि। स्वयमेवागतः शत्रुर्नामोक्तव्यः कृतात्मना। यो हि विक्लवया बुद्ध्या प्रसरं शत्रवे दिशेत् स हतो मन्दबुद्धिः स्यात् यथा का पुरुषस्तथा। तस्मात् सुदृष्टं कुरु जीवलोकं शरैः शितैस्त्वां विविधैर्नयामि। यमस्य गेहाभिमुखं हि पापं
रिपुं त्रिलोकस्य च राघवस्य। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे अष्टषष्ठितमः सर्गः।